అందరికీ నమస్కారం. శ్రీమాత్రే నమః. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. 108 దీపలక్ష్మి దేవతల స్తోత్రము, 20వ స్తోత్రము. ఓం హ్రీం శ్రీం హ్రీం సంతానలక్ష్మీ దేవ్యే నమః. సంతానలక్ష్మీ నమస్తుభ్యం. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं. सर्वसौभाग्यदायिनी. पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी. ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः. संतानलक्ष्मी नमस्तुभ्यं.
सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी। ॐ ह्रीं श्रीं ह्रीं संतानलक्ष्मी देव्ये नमः। संतानलक्ष्मी नमस्तुभ्यं सर्वसौभाग्यदायिनी पुत्रान् देहि धनं देहि पौत्रान् देहि सुदेश्वरी।